आज एकं मिथक वाक्यं प्रसिद्धम् अस्ति यत् संस्कृतं कोऽपि न इच्छति। इदानीं भवन्तः द्रष्टुं शक्नुवन्ति मुख्यधारायाः एतत् प्रथमं चलचित्रम् आगतमस्ति। एतस्य दर्शनार्थम् अस्माकं संस्कृतज्ञाः संस्कृत इच्छुकाः सम्प्रति कथं समायाताः। एतत् चलचित्रं द्रष्टुं महान् जनसम्मर्दः उल्लसितः, बहवः आगच्छन्ति। इदानीं स्थानं पूर्णं जातमस्ति, कोऽपि चीटिकां न लभते, पुनः पलायितः गच्छन्ति अप्राप्य। सर्वत्र इदानीं संस्कृतमय कोलाहलं विद्यते। ये कदापि सिनेमागृहम् अर्थात् चलचित्रगृहं न गतवन्तः ते अपि धौतवस्त्रं धृत्वा संस्कृतमातुः प्रथमचलचित्रं द्रष्टुम् आगतवन्तः। चन्द्रशेखर आजादस्य दिव्यदर्शनं कर्तुम् आगतवन्तः। पश्यन्तु इदानीं भवन्तः द्रष्टुं शक्नुवन्ति कियान् कोलाहलः विद्यते। अधः अपि सर्वत्र द्रष्टुं शक्नुवन्ति। एतदस्माकं सौभाग्यमेव स्यात्। अस्तु, नमो नमः, पुनर्मिलामः।